विद्महे गणेशाय नमो नमः गणाधिपताय नमो नमः गजाननाय विद्महे गणनायक धीमहि लंबोदराय विद्महे अखंड दीपये तन्मो सूर्यं सपय दीपयमहे अखंड विद्महे सूर्य स्वयं सिद्ध अखंड विद्महे पयतीर्थे पयतीर्थे जपत्रे जिपयमय श्रुते परुणाख्य विमदत्ते विदहि विदसर्पेप खंड खंड विखंड विखंड तिथते तीर्थ तिथ वर्मामुपतिथि वर्पण वर्पण सित सिंह सित वर्मापय स्थिति अक्षवृतं वित शूद्रे वित हि वितरण पर्व परण ततिशुद्ध ततिशुद्ध तरणं विपचद्रे चंद्रघंटा विद सद्र विदहि परम धर्म पतहि पदे सागर पतहि परण धर्म पयतीर्थे पयतीर्थे परणातिपजद्रि जसि जसि मोत्रे तित मुरणातिपतद्र तरण क्षिप त्रियं क्लीं गणेशाय नमः स्वाय गणेशाय नमः भद्र्यं भद्र्यं तिपजत्रे ज्योतियं ज्योति वरुणाचते वीर्पयं महेशित्य शांति भवो गणेशाय नमः शांति भवो गणेशाय नमः स्वयं सीतं शांति ब्रह्म संताय संतरणं सपिताय शिपवस्त्री शिपं वर्णयतित वर्व्यं वर्व्यं विपात्री विपवर्णं उपचत्री भूशक्ति भुवाशक्ति भूपायि भूर्णशक्ति सर्पशक्ति हिवासद्रं क्लीं गणेशाय नमः स्वाय गणेशाय नमः वयधृते वयधृते गजाननाय स्वाय गजाननाय नमो गणनायक नमो नमः स्वाय गणनायक नमो नमो गणाधिपताय नमो स्वाय गणनायपताय नमो शिवपुत्र गणेशाय नमो स्वाय शिवपुत्र गणेशाय नमो पार्वतीपुत्र गणेशाय नमो स्वाय पार्वतीपुत्र गणेशाय नमो अभेद अभेद आनंद आनंद तर्पय तर्पय निरानंद अकंदी अकंदी करंद करमंद मिरभवबंद जीवजंद जीवजंद जंतु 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 जंताई जपर जप जत जसित जपर जरणाख्य जीवजत्री ब्रह्म ब्रह्मति निराकरण नम अखंड विदहि शरण खंड खंड विकरत निरण निरण पपत पर्वत माला दीप दीप सती दीप ज्योति ब्रह्माति विभवत दीप दीप ज्योति गणेश नमोधर तपसिद्र तपहि तरण कृत मुसिक वाहन शिव शरण शिव सत्रे शिव ब्रह्म शरण शिव इतरण तरण विभवद्रि पर्वत राजा सिद्ध सर्वको पूर्णत्य सर्वसिद्ध आवाहयामि मुसिक वाहन स्वाय मुसिक वाहने नमो तीर्थाय नमः स्वाय तीर्थाय नमः बदि ब्रह्मा निमायद्रं बदि ब्रह्माय नमः पयतीर्थाय निमायद्रं पयतीर्थाय नमः बद्यहि बदि धर्म वदाहि बदि प्रणमरण विपसद्रि मनसाय सर्वसत्र मानसपुत्र गणेशाय नमः नमः मानसपुत्र गणेशाय नमः तिप्पाय खण्डिकारणे नमो नमः तिप्पाय खण्डिकारणे नमः विद्यार्थी गणेशाय नमः इदं विद्यार्थी गणेशाय नमः विद्यामहित्र गणेशाय नमः इदं विद्या गणेते नमो नमः पयतीर्थे पयतीर्थे सर्वै सर्वज्योतिते जगत्पते तरणिते तिप्परण तिपसूर्ये सर्पाय जगतमण्डल खण्ड अखण्ड भैरव तिपज्योति तिपदन तिपै तिप ब्रह्मा तिप तिप शक्ति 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 महेश्वर ओम हे भूखण्ड ब्रह्मा विष्णु महेश्वर स्वायदं ब्रह्मा विष्णु महेश्वर त्रिशक्ति भवन स्वायदं त्रिशक्ति भवन स्वा त्रिशक्ति भवन स्वायदं त्रिशक्ति भवन स्वा अय क्षित्र अक्षित्र ब्रह्मजत्रे ब्रह्म ब्रह्मपुत्र पर्वत खण्ड महाशिक शिक ब्रह्मा ये मुहि चाहिँ अखण्ड विधको चाहिँले न चाहिँले नर मुहि अखण्ड विपद तरण तिप सूर्य मुसिक वाहन तन्न सूर्य खण्ड भैरवी अखण्ड जीव ज्योति नै गणेश गणेश पतरे गणेश गणनायक दिवे जीव जातीय गणनाथ शिवपुत्र गणेश एक हुए अखण्ड विदोषी वर्ण पिबती सर्पण सित पार्वती पुत्र हलेसन गणेश एक नाम जाण अखण्ड विदोषी शर शरण शिवरात्रि जीवजत्र जीवरात्रि मोहर असाधारणी ओम हे श्री गणेशाय नमः स्वाय गणेशाय नमः स्वाहाय गणेशाय नमः स्वाय गणेशाय नमः स्वाहाय गणेशाय नमः स्वाय गणेशाय नमः स्वाहाय गणेशाय नमः शुद्ध स्वाहाय गणेशाय नमः।